नमो नमः। अष्टमकक्षायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं पञ्चमपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति धर्मे धमनं पापे पुण्यम् इति। धर्मे धमनं पापे पुण्यम् इति कथा मध्यप्रदेशस्य डिण्डोरी जनपदस्य परधानसमुदायस्य मध्ये प्रचलिता काचित् लोककथा वर्तते। इयं कथा पञ्चतन्त्रशैल्या विरचिता अस्ति। अस्यां कथायां स्पष्टीकृतं वर्तते यत् सङ्कटे आगते सति कथं चातुर्येण तस्य परिहारः कर्तुं शक्यते। पाठस्य प्रथमे भागे अस्माभिः पाठस्य वाचनं श्रुतम्। अधुना पाठस्य विवरणं कुर्मः। आदौ शीर्षकं पश्यन्तु। धर्मे धमनं पापे पुण्यम् इति पाठस्य शीर्षकं वर्तते। धर्मस्य कार्ये कष्टं, पापकार्ये च सुखं भवति इति अस्य आशयः। अस्यां कथायां सिंहः यथा विश्वासघातं करोति, अन्ते लोमशिका अपि तथैव करोति। शठे शाठ्यं समाचरेत् इति प्रसिद्धा उक्तिः अपि वर्तते। इदानीं शब्दार्थान् पश्यामः। धर्मे इत्यत्र धर्म इति अकारान्तपुल्लिङ्गशब्दः। सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् धर्मकार्ये अथवा परोपकारे। धमनम् इत्यत्र धमन इति अकारान्त नपुंसकलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् कष्टम् अथवा विश्वासघातः। पापे इत्यत्र पाप इति अकारान्त नपुंसकलिङ्गशब्दः। सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् पापकार्ये। पुण्यम् इत्यत्र पुण्य इति अकारान्त नपुंसकलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् शुभम् अथवा कल्याणम्। अधुना शीर्षकस्य भावार्थम् अवगच्छामः। भवति अर्थात् जायते। किं भवति? धमनं भवति। धमनं कुत्र भवति? धर्मे धमनं भवति। पापे किं भवति? पापे पुण्यं भवति। अधुना पाठस्य प्रथमं वाक्यं पठामः। आसीत् कश्चित् चञ्चलो नाम व्याधः। कश्चित् चञ्चलः नाम व्याधः आसीत् इति वाक्यस्य अन्वयः। इदानीं शब्दार्थान् पश्यन्तु। चञ्चलः इत्यत्र चञ्चल इति अकारान्तपुल्लिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् संज्ञापदम् अस्ति। अर्थात् चञ्चलः नाम व्यक्तिः। नाम इत्यत्र नामन् इति नकारान्त नपुंसकलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति। नामकः इत्यर्थः। व्याधः इत्यत्र व्याध इति अकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः
एकवचनम् अस्ति। आखेटकः इत्यर्थः। हिन्द्यर्थः शिकारी। आसीत् इति अस्मिन् क्रियापदे अस् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनं वर्तते। अभवत् इत्यर्थः। हिन्द्यर्थः था इति। भावार्थः आसीत् अर्थात् अभवत्। कः आसीत्? कश्चित् व्याधः आसीत्। किं नाम व्याधः आसीत्? चञ्चलः नाम व्याधः आसीत् इति। व्याधः इति पदस्य कः अभिप्रायः? व्याधः अर्थात् आखेटकः इति अभिप्रायः। अग्रिमं वाक्यं पश्यन्तु। पक्षिमृगादीनां ग्रहणेन सः स्वीयां जीविकां निर्वाहयति स्म। सः चञ्चलः नाम व्याधः स्वकीयं जीवननिर्वाहं वन्यपक्षिणां पशूनां च ग्रहणेन करोति स्म इति वाक्यस्य भावार्थः। इदानीम् अस्य शब्दार्थान् पश्यामः। सः इत्यत्र तद् इति दकारान्त सर्वनाम शब्दः। पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् चञ्चलनामकः व्याधः। स्वीयाम् इत्यत्र स्वीया इति आकारान्त स्त्रीलिङ्ग शब्दः। द्वितीया विभक्तिः एकवचनम् अस्ति। स्वकीयाम् इत्यर्थः। जीविकाम् इत्यत्र जीविका इति आकारान्त स्त्रीलिङ्ग शब्दः। द्वितीया विभक्तिः एकवचनम् अस्ति। आजीविकाम् इत्यर्थः। पक्षिमृगादीनाम् इत्यत्र पक्षिमृगादि इति इकारान्त पुल्लिङ्ग शब्दः। षष्ठी विभक्तिः बहुवचनम् अस्ति। अर्थात् वन्यपक्षिणां पशूनां। निर्वाहयति इति अस्मिन् क्रियापदे निर् उपसर्गः। वः इति धातुः णिच् प्रत्ययः लट्लकारः प्रथमपुरुषः एकवचनं च वर्तते। निर्वाहं करोति इत्यर्थः। स्म इति भूतकालबोधार्थकम् अव्ययम्। अस्य प्रयोगः लट्लकारस्य क्रियापदेन सह भवति इति। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावं जानीमः। निर्वाहयति स्म अर्थात् निर्वाहं करोति स्म। कः निर्वाहयति स्म? सः निर्वाहयति स्म। वाक्ये सः इति पदं कस्मै प्रयुक्तम्? वाक्ये सः इति पदं व्याधाय प्रयुक्तम्। सः व्याधः कां निर्वाहयति स्म? सः व्याधः जीविकां निर्वाहयति स्म। सः व्याधः कीदृशीं जीविकां निर्वाहयति स्म? सः व्याधः स्वीयां जीविकां
निर्वाहयति स्म। सः व्याधः स्वीयां जीविकां कथं निर्वाहयति स्म? सः व्याधः ग्रहणेन स्वीयां जीविकां निर्वाहयति स्म। सः व्याधः केषां ग्रहणेन स्वीयां जीविकां निर्वाहयति स्म? सः व्याधः पक्षिमृगादीनां ग्रहणेन स्वीयां जीविकां निर्वाहयति स्म इति। अधुना अग्रिमं वाक्यं पठामः। एकदा सः वने जालं विस्तीर्य गृहम् आगतवान्। एकवारं सः आखेटकः वने जालस्य विस्तारं कृत्वा गृहं प्रति आगच्छत् इति भावार्थः। अधुना शब्दार्थान् पश्यन्तु। एकदा इति अव्ययपदम् अस्ति, अर्थात् एकवारं। सः अर्थात् चञ्चलः नाम व्याधः। वने इत्यत्र वन इति अकारान्त नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अरण्ये इत्यर्थः। जालम् इत्यत्र जाल इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। जन्तूनां ग्रहणार्थं तन्तूनां पाशम् इत्यर्थः। विस्तीर्य इत्यत्र वि उपसर्गः स्त्रीधातुः ल्यप् प्रत्ययः च वर्तते। अस्य प्रयोगः अव्ययत्वेन क्रियते। विस्तारं कृत्वा इत्यर्थः। गृहम् इत्यत्र गृह इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। आवासम् इत्यर्थः। आगतवान् इति अस्मिन् क्रियापदे आङ् उपसर्गः गम् इति धातुः तवतु प्रत्ययः वर्तते। आगच्छत् इत्यर्थः। अधुना वाक्यस्य भावम् अवगच्छामः। आगतवान् अर्थात् आगच्छत्। कः आगतवान्? सः व्याधः आगतवान्। सः व्याधः कुत्र आगतवान्? सः व्याधः गृहम् आगतवान्। सः व्याधः कदा गृहम् आगतवान्? सः व्याधः एकदा गृहम् आगतवान्। सः व्याधः कुत्र जालं विस्तीर्य गृहम् आगतवान्? सः व्याधः वने जालं विस्तीर्य गृहम् आगतवान्। इदानीम् अग्रिमं वाक्यं पठामः। अन्यस्मिन् दिवसे प्रातः काले यदा चञ्चलः वनं गतवान् तदा सः दृष्टवान् यत् तेन विस्तारिते जाले दौर्भाग्यात् एकः व्याघ्रः बद्धः आसीत्। अग्रिमे दिने प्रातः काले यदा चञ्चलः वनम् अगच्छत् तदा सः अपश्यत् यत् तेन यत् जालं प्रसारितम् आसीत् तस्मिन् जाले दौर्भाग्यवशात् एकः व्याघ्रः निबद्धः आसीत् इति वाक्यस्य भावः। सम्प्रति वाक्यस्य शब्दार्थान् ज्ञास्यामः। अन्यस्मिन् इत्यत्र अन्य इति अकारान्त सर्वनाम शब्दः पुल्लिङ्गम् सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात्
अग्रिमे। दिवसे इत्यत्र दिवस इति अकारान्त पुल्लिङ्गशब्दः सप्तमी विभक्तेः एकवचनम् अस्ति। दिने इत्यर्थः। प्रातः काले इत्युक्ते प्रभातसमये। प्रातः इति अव्ययपदम् प्रभातम् इत्यर्थः। काले इत्यत्र काल इति अकारान्त पुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। समये इत्यर्थः। यदा इति कालबोधकम् अव्ययपदम्। चञ्चलः चञ्चल अकारान्त पुल्लिङ्ग प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् चञ्चल नामकः व्याधः। वनम् इत्यत्र वन इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। अरण्यम् इत्यर्थः। गतवान् इति अस्मिन् क्रियापदे गम् धातुः क्तवतु प्रत्ययः पुल्लिङ्गम् प्रथमा विभक्तिः एकवचनम् अस्ति। अगच्छत् इत्यर्थः। तदा इति कालबोधकम् अव्ययपदम्। सः अर्थात् चञ्चलः। दृष्टवान् इति अस्मिन् क्रियापदे दृश् धातुः क्तवतु प्रत्ययः पुल्लिङ्गम् प्रथमा विभक्तिः एकवचनम् अस्ति। अपश्यत् इत्यर्थः। यत् इति अव्ययपदम् अस्ति। अर्थात् कि इति हिन्द्यर्थः। तेन इत्यत्र तद् इति दकारान्त सर्वनामशब्दः पुल्लिङ्गम् तृतीया विभक्तिः एकवचनम् अस्ति। अर्थात् चञ्चलेन। विस्तारिते इत्यत्र विस्तारित इति अकारान्त पुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। प्रस्तारिते इत्यर्थः। जाले इत्यत्र जाल इति अकारान्त नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। पाशे इत्यर्थः। दौर्भाग्यात् इत्यत्र दौर्भाग्य इति अकारान्त नपुंसकलिङ्गशब्दः पंचमी विभक्तेः एकवचनम् अस्ति। दौर्भाग्यकारणात् इत्यर्थः। एकः इत्यत्र एक इति अकारान्त संख्यावाचक सर्वनामशब्दः पुल्लिङ्गम् प्रथमा विभक्तेः एकवचनम् अस्ति। अर्थात् एकः इति संख्यावाचकपदम्। व्याघ्रः इत्यत्र व्याघ्र इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। सिंहः इत्यर्थः। बद्धः इत्यत्र बद्ध इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् निबद्धः। आसीत् इति अस्मिन् क्रियापदे अस् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनं च वर्तते। अभवत् इत्यर्थः। अधुना वाक्यस्य भावार्थम् अवगच्छामः। गतवान् अर्थात् अगच्छत्। कः गतवान्? चञ्चलः
गतवान्। चञ्चलः कुत्र गतवान्? चञ्चलः वनं गतवान्। चञ्चलः वनं कदा गतवान्? चञ्चलः प्रातः काले वनं गतवान्। चञ्चलः कस्मिन् दिने प्रातः काले वनं गतवान्? चञ्चलः अन्यस्मिन् दिने प्रातः काले वनं गतवान्। दृष्टवान् अर्थात् अपश्यत्। कः दृष्टवान्? सः दृष्टवान्। वाक्ये सः इति पदं कस्मै प्रयुक्तम्? वाक्ये सः इति पदं चञ्चलाय प्रयुक्तम्। आसीत् अर्थात् अभवत्। कः आसीत्? एकः व्याघ्रः आसीत्। व्याघ्रः कीदृशः आसीत्? व्याघ्रः बद्धः आसीत्। व्याघ्रः कस्मिन् बद्धः आसीत्? व्याघ्रः जाले बद्धः आसीत्। व्याघ्रः कीदृशे जाले बद्धः आसीत्? व्याघ्रः विस्तारिते जाले बद्धः आसीत्। व्याघ्रः केन विस्तारिते जाले बद्धः आसीत्? व्याघ्रः तेन विस्तारिते जाले बद्धः आसीत्। अस्मिन् वाक्ये तेन इति पदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये तेन इति पदं चञ्चलाय प्रयुक्तम्। कस्मात् व्याघ्रः चञ्चलेन विस्तारिते जाले बद्धः जातः? दौर्भाग्यात् व्याघ्रः चञ्चलेन विस्तारिते जाले बद्धः जातः। तदा चञ्चलः किं कृतवान् इति अधुना पश्यामः। सोऽचिन्तयत् व्याघ्रः मां खादिष्यति, अत एव पलायनं करणीयम्। चञ्चलः चिन्तितवान्, एषः व्याघ्रः मां भक्षयिष्यति, अत एव अहम् इतः पलायनं करोमि इति वाक्यस्य भावार्थः। इदानीं शब्दार्थान् पश्यामः। सोऽचिन्तयत् इत्यत्र सः अचिन्तयत् इति सन्धिविच्छेदः। सः इत्यत्र तद् इति दकारान्तसर्वनामशब्दः। पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् चञ्चलः व्याधः अचिन्तयत् इति। अस्मिन् क्रियापदे चिन्त् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनं च वर्तते। चिन्तनम् अकरोत् इत्यर्थः। खादिष्यति इति अस्मिन् क्रियापदे खाद् इति धातुः लिट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। भक्षणं करिष्यति इत्यर्थः। अत एव इति अव्ययपदम् अस्ति, अर्थात् एतस्माद् एव इति। पलायनम् इत्यत्र पलायन इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् धावनम्। करणीयम् इत्यत्र करणीय इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, कर्तव्यम् इत्यर्थः। अचिन्तयत् अर्थात्
चिन्तनम् अकरोत्। कः अचिन्तयत्? सः व्याधः अचिन्तयत्। सः व्याधः किम् अचिन्तयत्? सः व्याधः अचिन्तयत् यत् व्याघ्रः मां खादिष्यति, अत एव पलायनं करणीयम् इति। खादिष्यति अर्थात् भक्षयिष्यति। कः खादिष्यति? व्याघ्रः खादिष्यति। व्याघ्रः कं खादिष्यति? व्याघ्रः मां खादिष्यति। वाक्ये माम् इति पदं कस्मै प्रयुक्तम्? वाक्ये माम् इति पदं चञ्चलाय प्रयुक्तम्। व्याघ्रः मां खादिष्यति इति विचिन्त्य चञ्चलः किं कर्तुं चिन्तयति? व्याघ्रः मां खादिष्यति इति विचिन्त्य चञ्चलः पलायनं कर्तुं चिन्तयति। अग्रे किम् अभवत् इति अधुना पश्यामः। व्याघ्रः न्यवेदयत्, भो मानव, कल्याणं भवतु ते। यदि त्वं मां मोचयिष्यसि तर्हि अहं त्वां न हनिष्यामि। व्याघ्रः निवेदनं कृतवान्, हे मानव, भवतः कल्याणं भवतु। यदि त्वं जालात् बहिः आगन्तुं मम साहाय्यं करिष्यति तर्हि अहं त्वां न मारयिष्यामि इति वाक्यस्य भावार्थः। अधुना वाक्यस्य शब्दार्थान् पश्यन्तु। न्यवेदयत् इति अस्मिन् क्रियापदे नि उपसर्गः, विद् इति धातुः लङ् लकारस्य रूपं वर्तते। अस्य अर्थः भवति निवेदनम् अकरोत्। भो इति संबोधनवाचकपदम् अस्ति, अर्थात् हे मानव इत्यत्र मानव अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तेः एकवचन संबोधनपदम् अस्ति, अर्थात् हे मानव। कल्याणम् इत्यत्र कल्याण इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् शुभम् भवतु इति। अस्मिन् क्रियापदे भू इति धातुः लोट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। अस्तु इत्यर्थः। ते इत्यत्र युष्मद् इति दकारान्त सर्वनामशब्दः षष्ठी विभक्तेः एकवचनस्य वैकल्पिकं रूपम् अस्ति, अर्थात् चञ्चलस्य। तव इत्यर्थः। त्वम् इत्यत्र युष्मद् इति दकारान्त सर्वनामशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् व्याधः। माम् इत्यत्र अस्मद् इति दकारान्त सर्वनामशब्दस्य द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् व्याघ्रम् मोचयिष्यसि इति। अस्मिन् क्रियापदे मुच् इति धातुः णिच् प्रत्ययः लृट् लकारः मध्यमपुरुषः एकवचनं च वर्तते। मुक्तं करिष्यसि इत्यर्थः। तर्हि इति अव्ययपदम् अस्ति, अर्थात् तदा। अहम् इत्यत्र अस्मद् इति दकारान्त सर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति,
अर्थात् व्याघ्रः। त्वाम् इत्यत्र युष्मत् इति दकारान्त सर्वनाम शब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् चञ्चलम्। न इति निषेधार्थबोधकम् अव्ययपदम् अस्ति। नहि इत्यर्थः। हनिष्यामि इति अस्मिन् क्रियापदे हन् इति धातुः लृट् लकारः उत्तमपुरुषः एकवचनम् अस्ति। मारयिष्यामि इत्यर्थः। व्याघ्रः न्यवेदयत्, भो मानव, कल्याणं भवतु ते। यदि त्वं मां मोचयिष्यसि तर्हि अहं त्वां न हनिष्यामि। इदानीम् अस्य वाक्यस्य भावं जानीमः। न्यवेदयत् अर्थात् निवेदितवान्। कः न्यवेदयत्? व्याघ्रः न्यवेदयत्। वाक्ये भो मानव इति सम्बोधनपदं कस्मै प्रयुक्तम्? वाक्ये भो मानव इति सम्बोधनपदं चञ्चलाय प्रयुक्तम्। व्याघ्रः किं न्यवेदयत्? व्याघ्रः न्यवेदयत्, भो मानव, कल्याणं भवतु ते। यदि त्वं मां मोचयिष्यसि तर्हि अहं त्वां न हनिष्यामि इति। भवतु अर्थात् भवेत्। किं भवतु? कल्याणं भवतु। कस्य कल्याणं भवतु? ते अर्थात् तव कल्याणं भवतु। वाक्ये ते इति पदं कस्मै प्रयुक्तम्? वाक्ये ते इति पदं चञ्चलाय प्रयुक्तम्। मोचयिष्यसि अर्थात् मुक्तं करिष्यसि। कः मोचयिष्यति? चञ्चलः मोचयिष्यति। चञ्चलः कं मोचयिष्यति? चञ्चलः व्याघ्रं मोचयिष्यति। वाक्ये त्वम् इति पदं कस्मै प्रयुक्तम्? वाक्ये त्वम् इति पदं चञ्चलाय प्रयुक्तम्। अस्मिन् वाक्ये माम् इति पदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये माम् इति पदं व्याघ्राय प्रयुक्तम्। हनिष्यामि अर्थात् मारयिष्यामि। कः न हनिष्यति? व्याघ्रः न हनिष्यति। व्याघ्रः कं न हनिष्यति? व्याघ्रः चञ्चलं न हनिष्यति। अस्मिन् वाक्ये अहम् इति पदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये अहम् इति पदं व्याघ्राय प्रयुक्तम्। वाक्ये त्वाम् इति पदं कस्मै प्रयुक्तम्? वाक्ये त्वाम् इति पदं चञ्चलाय प्रयुक्तम्। मित्राणि, एतावता अस्माभिः पञ्चमपाठस्य द्वितीयः भागः पठितः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।